नयनं पलकं चटकः औषधं नगरं कमलं। यशस्वी भवति जानाति अस्माकं विद्यालये संस्कृत कक्षा आगमिष्यति। एवं संस्कृत कक्षा किं भविष्यति? तद्विषये तात एव सम्यक् वक्तुं शक्नोति। भवतु तर्हि तातमेव पृच्छामि। तातु संस्कृत कक्षा किं भविष्यति? आम यशस्वी, गुजरात सर्वकारस्य शिक्षण विभाग द्वारा गुजरात राज्य संस्कृत बोर्ड माध्यमेन एषा संस्कृत कक्ष नामक एका योजना अस्ति। वस्तुतः संस्कृत सप्ताह महोत्सव योजना अंतर्गत एषः संस्कृत कक्षः अस्ति। ये स्वस्य विद्यालये संस्कृत कक्षं कर्तुम् इच्छन्ति तेभ्यः गुजरात सर्वकारः संस्कृत बोर्ड माध्यमेन 50,000 रूप्यकाणि अनुदानं रूपेण ददति। तेन माध्यमेन वयं संस्कृत कक्षस्य आयोजनं कर्तुं शक्नुमः। संस्कृत कक्षे संस्कृत क्रीडनकानि अपि भवन्ति, संस्कृत पाठ्योपकरणानि अपि भविष्यन्ति। यथा यथार्थः संस्कृतं वदति, यथा भवती संस्कृतं वदति, तथैव गुजरातस्य सर्वे बालकाः संस्कृतं वक्तुं शक्नुवन्ति। तेषां कृते एषः संस्कृत कक्षः बहु लाभकारकः भविष्यति। अतः भवती अपि भवत्याः विद्यालये संस्कृत कक्षम् इच्छति तर्हि विद्यालयेन आवेदनपत्रं तत्र गुजरात राज्य संस्कृत बोर्ड मध्ये करणीयं भवति। यः कोऽपि आवेदनं करोति तेभ्यः संस्कृत कक्ष योजना प्राप्तुं शक्यते। अतः गुजरातस्य सर्वे बालकाः अपि संस्कृत सम्भाषणं कर्तुं शक्नुवन्ति।